ईपीजी पाठशालायां भवतां समेषां स्वागतम्। अहमस्मि रमाकान्तपाण्डेयः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य मुक्तस्वाध्यायपीठे निदेशकत्वेन आचार्यत्वेन च कार्यं कुर्वन्नस्मि। भवन्तः अस्मिन् पाठ्यक्रमे वयं नैषधीयचरितस्य प्रथमसर्गं पठन्तः स्मः। तत्र 4 पाठाः अस्माभिः पठिताः। इदानीं पञ्चमे पाठे अस्माभिः हंसविषयिणी कथा पठिष्यते। भवन्तः जानन्ति यत् नैषधीयचरितम् अतीव महत्त्वपूर्णं महाकाव्यं वर्तते। अस्य प्रणेता श्रीहर्षः अपि यथा सुकविः तथैव महान् शास्त्रज्ञः पण्डितः आसीत्। तेन नैषधीयचरितस्य प्रथमसर्गे राज्ञो नलस्य नैके विशेषाः वर्णिताः। अत्र अस्मिन् पाठे तस्य हंसदर्शनादिविषयाः तेन वर्णिताः सन्ति। त एव विषयाः अत्र अस्मिन् पाठे वयं पठिष्यामः। तत्र हंसस्य दर्शनं, पुनः हंसदर्शनेन नलस्य मनोभावः, पुनः हंसस्य नलग्रहणेन कीदृशी मानसिकी स्थितिः जायते इति सर्वम् अस्मिन् पाठे वयं पठिष्यामः। अत्र नलस्य सकौतुकं हंसदर्शनं हंसनिग्रहणं च इति विषयः पठिष्यते। तत्र आदौ सरोवरे विद्यमानस्य हंसस्य वर्णनं, तदनन्तरं हंसदर्शनेन नलस्य भावान्तरं, तदनन्तरं नलस्य हंसग्रहणचापल्यं, तदनन्तरं हंसस्य शयनावस्थावर्णनं, शयानं हंसं दृष्ट्वा नलस्य भावना, नलस्य पादुकावर्णनं, नलस्य हंसग्रहणम् इति अतीव संक्षेपेण एते विषयाः अस्माभिः पठिष्यन्ते। तत्र सरोवरे विद्यमानस्य हंसवर्णनं यथा पयोधिलक्ष्मीमुषिकेलिपल्वले रिरंसुहंसीकलनादसादरं स तत्र चित्रं विचरन्तमन्तिके हिरण्मयं हंसमवोधिनैषधः प्रियासु बालासु रतिक्षमासु च द्विपत्रितं पल्लवितं च बिभ्रतं स्मरार्जितं रागमहीरुहाङ्कुरं मिषेण चञ्चोश्चरणद्वयस्य इति पद्यद्वयं हंसवर्णनपरम्। अस्य पदच्छेदः पयोधिलक्ष्मीमुषि केलिपल्वले रिरंसुहंसीकलनाद सादरं स तत्र चित्रं विचरन्तम् अन्तिके हिरण्मयं हंसम् अबोधि नैषधः प्रियासु बालासु रतिक्षमासु च द्विपत्रितं पल्लवितं च बिभ्रतं स्मर अर्जितं रागमहीरुह अंकुरं मिषेण चंचोः चरणद्वयस्य इति पदच्छेदः। अन्वयः स नैषधः पयोधिलक्ष्मीमुषि तत्र केलिपल्वले रिरंसुहंसीकलनादसादरं बालासु रतिक्षमासु च प्रियासु चंचोः चरणद्वयस्य च मिषेण द्विपत्रितं पल्लवितं च स्मरार्जितं रागमहीरुहाङ्कुरं बिभ्रतं अन्तिके विचरन्तं चित्रं हिरण्मयं हंसम् अबोधि। शब्दार्थः सः पूर्वोक्तः नैषधः, अर्थात यस्य अस्माभिः पूर्वेषु पाठेषु चर्चा कृता, सः नैषधः नलः पयोधिलक्ष्मीमुषि, पयोधि समुद्रः, तस्य लक्ष्मीं सौन्दर्यं यः चोरयति, अर्थात समुद्रशोभाहरः, तादृशे तडागे केलिपल्वले क्रीडासरसि रिरंसुहंसीकलनादसाधरं रमणेच्छु याः हंसपत्न्यः सन्ति तासां मधुरशब्दसस्पृहं बालासु आसन्न यौवनासु अरतिक्षमास्विति भावः, रतिक्षमासु च रमणसमर्थासु युवतीस्विति भावः। इत्थं द्विविधासु प्रियासु वल्लभासु क्रमात् चंचोः द्विखण्डत्वेन साम्यात् इयम् उक्तिः पल्लवितं च संजातपल्लवत्वं च चरणयोः विश्रिमारङ्गुलित्वेन चरणयोः पादयोः पल्लवसाम्यात् इयम् उक्तिः स्मरार्जितं कामोपार्जितं स्मरेणैव वृक्षरोपणेन उत्पादात् इति भावः।
रागमहीरुहाङ्कुरम् अनुरागवृक्षनूतनो नोद्भिदं बिभ्रतं धारयन्तं चञ्चुपुटमिषेण द्विपत्रितं बालागोचररागं चरणमिषेण पल्लवितं युवतिविषये रागं च धारयन्तम् इति भावः। अन्तिके हंसी निकटे विचरन्तं गच्छन्तं विहारं कुर्वन्तं चित्रम् अद्भुतं हिरण्मयं सुवर्णमयं हंसम् अबोधि ज्ञातवान् अद्राक्षीति इत्यर्थः। भावार्थः से वर्तते समुद्रशोभाहरणे विहारसरोवरे रमणेच्छुकानां हंसीनाम् अव्यक्तमधुरशब्देषु अभिलापेक्षुकः बालासु वल्लभासु च प्रियासु चंचोः चरणद्वयस्य च व्याजेन सञ्जातद्विपत्रं पल्लवयुक्तं च कामदेवोपार्जितं अनुरागरूपवृक्षाङ्कुरं धारयित्वा हंसी निकटे विचित्रं हंसं दृष्टवान् सः राजा नलः। अत्र विशेषः नैषधः अर्थात् निषधदेशस्य राजा नलः। पयोधिलक्ष्मीमुषि पयोधेः समुद्रस्य लक्ष्मीः शोभा पयोधिशोभा तां मुष्णाति इति पयोधिलक्ष्मीमुट् तस्मिन् पयोधिलक्ष्मीमुषि सप्तमी विभक्तौ लक्ष्मीमुषि इति रूपं वर्तते। केलिपल्लवे केलेः पल्लवं तस्मिन् रिरंसु हंसी कलनादसादरं रन्तुम् इच्छवः रिरंसवः ताश्च ताः हंस्यः कलश्चासौ नादः आदरेण सहितः साधरः रिरंसु हंसीनां कलनादः तस्मिन् सादरः इति रिरंसु हंसी कलनाद सादरः। तं रतिक्षमासु रतौ क्षमा तासु पल्लवितं पल्लवं संजातम् अस्य तं स्मरार्जितं स्मरेण अर्जितः तं रागमहीरुहाङ्कुरं राग एव महीरुहः रागमहीरुहः तस्य अंकुरः रागमहीरुहाङ्कुरः तं बिभ्रतं धारयन्तं हिरण्मयं हिरण्यस्य विकारः हिरण्मयं तादृशं नलम् अबोधि ज्ञातवान् दृष्टवान् इत्यर्थः। अलङ्कारः अत्र पयोधिलक्ष्मीमुषि इत्यत्र कथं पयोधिलक्ष्मीं केलिपल्लवो हरति इत्यनेन वस्तुसम्बन्धः सम्भवं भूत्वा पयोधिलक्ष्मीसदृशं लक्ष्मीबोधनेन निदर्शन अलङ्कारः वर्तते। प्रियासु बालासु रतिक्षमासु इत्यत्र यथासङ्ख्य रूपक कैतवापहनुतेश्च संकरोऽलङ्कारः वर्तते। इदानीं हंसदर्शनेन नलस्य भावान्तरं पश्यन्तु। तत्र हंसदर्शनेन नलस्य कीदृशः भावान्तरः जायते इति वयं पठामः। महीमहेन्द्रस्तमवेक्ष्य सक्षणं सकुन्तमेकान्तमनोविनोदिनं प्रियावियोगाद्विधुरोऽपि निर्भरं कुतूहलाक्रान्तमनामनागभूत्। अस्य पदच्छेदः महीमहेन्द्रः तम् अवेक्ष्य स क्षणं सकुन्तं एकान्तमनोद्विनोदिनं प्रियावियोगाद्विधुरः अपि निर्भरं कुतूहल आक्रान्तमनाक् अभूत्। अन्वयः महीमहेन्द्रः सः एकान्तमनोविनोदिनं तं सकुन्तं क्षणम् अवेक्ष्य प्रियावियोगात् निर्भरं विधुरः अपि मनाक् कुतूहलाक्रान्तमनाः अभूत्। शब्दार्थः महीमहेन्द्रः पृथ्वीन्द्रः मही पृथ्वी तस्य महेन्द्रः राजा महीमहेन्द्रः अर्थात् नलः एकान्तमनोविनोदिनं नितान्तचित्राह्लादकं तं पूर्वोक्तं सकुन्तं हंसपक्षिणं क्षणं किञ्चित्कालम् अवेक्ष्य दृष्ट्वा प्रियावियोगात् दैताविरहात् दमयन्ती वियोगात् इत्यर्थः। निर्भरम् अतिमात्रं विधुरः अपि विह्वलः अपि मनाक् ईषत् कुतूहलाक्रान्तमनाः कुतूहलाडम्बितचित्रम् अभूत् अभवत्। गृहीतं नलं तं हंसं गृहीतुकामोऽभूत् इत्यर्थः। भावार्थः राजा नलः चित्ताह्लादकं तं हंसं विलोक्य कञ्चित्कालं यावत् दमयन्ती वियोगात् अपि विह्वलः भूत्वा ईषत् कुतूहलाक्रान्तमनाः अभवत् इति भावः। विशेषः महीमहेन्द्रः महांश्चासौ इन्द्रः एकान्तमनोविनोदितं मनोविनोदयतीति मनोविनोदी एकान्तं यथा स्यात् तथा मनोविनोदी
तम एकांत मनोविनोदिनम प्रिया वियोगात प्रियायाः वियोगः प्रिया वियोगः तस्मात् प्रिया वियोगात कुतूहलाक्रांत मनाः आक्रांतं मनो यस्य सः कुतूहलाक्रांत मनाः कुतूहलेन आक्रांत मनाः आक्रांतं मनो यस्य सः अर्थात कुतूहलेन आक्रांत मनाः। अलंकारः मही महेन्द्रः इत्यत्र अनुप्रासः अलंकारः विशेषस्यालंकारः वर्तते। इदानीं नलस्य हंसग्रहणचापल्यं पठन्तु। अवश्य भव्येष्वनवग्रह ग्रह यथा दिशा धावति वेधसः स्पृहा तृणेन वात्येव तयानुगम्यते जनस्य चित्तेन भृशावसात्मनां। पदच्छेदः अवश्य भव्येषु अनवग्रह ग्रह यथा दिशा धावति वेधसः स्पृहा तृणेन वात्या इव अनुगम्यते जनस्य चित्तेन भृश अवसात्मना। अन्वयः अवश्य भव्येषु अनवग्रह ग्रहाः वेधसः स्पृहा यथा दिशा धावति तया भृशावसात्मना जनस्य चित्तेन तृणेन वात्या इव अनुगम्यते। शब्दार्थः धीरोदात्तः नलः कथम हंसग्रहणात्मके चापल्ये प्रत्यवर्तिष्ठ इति आशंक्य समाधत्ते। अवश्य भव्येषु नियत भवितव्येषु विषयेषु अनवग्रहग्रह अप्रतिबंध निर्बंधाः निरंकुशाभिनिवेशः इति भावः। वेधसः ब्राह्मणः स्पृहा इच्छा यया दिशा येन मार्गेण धावति गच्छति तया दिशा भृशावसात्मना अत्यर्थपरतंत्र स्वभावेन जनस्य लोकस्य चित्तेन मानसेन तृणेन वात्या इव वातसमूह इव अनुगम्यते वेधसा वात्वा समूह इव अनुगम्यते वेधसः स्पृहा। भावार्थः नियमेन भवितव्येषु विषयेषु प्रतिबंधरहित आग्रहयुक्ता ब्राह्मणः इच्छा यया दिशा गच्छति तया दिशा एव पराधीनयुक्तस्य जनस्य चित्तम अनुगमनम आचरति यथा तृणम वायुसमूहस्य अनुगमनं करोति इत्यर्थः। अर्थात यथा विधि प्रेरयति तथा लोकः करोति इत्यर्थः। अप्रतिबंधा वात्या यया दिशा धावति तया दिशा निहिसारत्वात् वात परतंत्रेण तृणेन सा वात्या अनुगम्यते तया इत्यर्थः। अवश्यं भावी भयमी परिणयनानुकूले विधि प्रेरिते हंसे कौतुकं जातम इति भावः। विधि प्रेरितत्वादेव नलस्वीय ग्रहण पूर्वमोचन द्वारा नलस्योपकारार्थं सैन्य सन्निधौ अपि बुद्धिपूर्वं निदद्रौ इति भावः। यद्वा अनेन आकारेण तेन न ज्ञातः तथापि विधिवशादेव भाविन्यपि सुखे अंतःकरणं सोत्साहम् अभवत् इत्यर्थः। विशेषः अनवग्रहग्रहाः अविद्यमानः अवग्रहः यस्मिन् सः भृशावसात्मना अवशः अनधीनः आत्मा स्वभावः यस्य सः भृशं यथा स्यात् तथा अवसात्मा तेन भृशावसात्मना। वात्या वातानां समूहः। अलंकारः वात्येव इत्यत्र उपमा अलंकारः वर्तते तस्य लक्षणं साधर्म्यम् उपमा भेदे इति मम्मटेन काव्यप्रकाशे उक्तम्। इदानीं हंसस्य शयनावस्थावर्णनं पठन्तु। सः हंसः कथं शयनं कृतवान् इति पठन्तु। अथावलम्ब्य क्षणमेकपादिकां तदा निदद्रावुपपल्लवं खगः सतिर्यगावर्जितकन्धरः शिरः पिधाय पक्षेण रतिक्लमालसः। अत्र पदच्छेदः अथ अवलम्ब्य क्षणम् एकपादिकां तदा निदद्रौ उपपल्वलं खगः स तिर्यक् आवर्जितकन्धरः शिरः पिधाय पक्षेण रतिक्लमः अलसः। रतिक्लमः आलसः। अन्वयः अथ रतिक्लमालसः खगः तदा एकपादिकाम् अवलम्ब्य तिर्यगावर्जितकन्धरः पक्षेण शिरः पिधाय उपपल्लवं क्षणं निदद्रौ।
शब्दार्थः अथ नलोत्कंठोत्पत्त्यनन्तरम अर्थात आदौ नलः हंसं दृष्टवान् नलस्य मनसि तस्य ग्रहणेच्छा जाता तदनन्तरं रतिक्लमालसः सुरतखेदालस्य युक्तः सः पूर्वोक्तः खगः पक्षीहंसः इत्यर्थः तदा तस्मिन् क्षणे एकपादावस्थानक्रियाम् अवलम्ब्य आश्रित्य तिर्यगावर्जित कंधरः तिर्यगावर्तितग्रीवः सन् पक्षेण पतत्रेण शिरः मूर्धानं पिधाय आच्छाद्य उपपल्वलं क्रीडासरोवर निकटे क्षणं कञ्चित् कालं यावत् निदद्रौ सुस्वाप सः तत्र निद्रां लब्धवान् इति भावः। भावार्थः अनन्तरं सः खगः हंसः सुरतखेदेन अलसः भूत्वा सरः समीपे कञ्चित् कालं यावत् निद्रां चक्रे। कथं सः निद्रां कृतवान् तदर्थं वदति। स्वपक्षेण शिरः पिधाय सः निद्रां कृतवान्। विशेषः रतिक्रमालसः रतेः क्लमः रतिक्लमः तेन अलसः रतिक्रमालसः खगः खे आकाशे गच्छति इति खगः एकपादिकाम् एकः पादः यस्यां सा एकपादिका ताम तिर्यगावर्जित कंधरः तिर्यक आवर्जिता कंधरा येन सह पिधाय उपपल्वलं पल्लवस्य समीपे सामीप्ये अव्ययी भावः। अलंकारः अत्र हंसस्य स्वभावस्य वर्णनकारणात् स्वभावोक्तिः अलंकारः वर्तते। इदानीं शयानं हंसं दृष्ट्वा नलस्य कीदृशी भावना उदेति इति वर्णयति कविः। सनालमात्मानननिर्जितप्रभं ह्रियानतं कञ्चनमम्बुजन्म किम् अबुद्धतं विद्रुमदण्डमण्डितं सपीतमम्भः प्रभुचामरं च किम्। पदच्छेदः सनालम् आत्मानननिर्जितप्रभं ह्रिया नतं काञ्चनम् अम्बुजन्म किम् तथा विद्रुमदण्डमण्डितं पीतं सह अम्भः प्रभुचामरं च किम्। अन्वयः सः तम् आत्मानननिर्जितप्रभं ह्रियानतं सनालं काञ्चनम् अम्बुजन्म किम् तथा विद्रुमदण्डमण्डितं पीतम् अम्भः प्रभुचामरं च किम् इति अबुद्ध। शब्दार्थः सः नलः तं हंसम् आत्मानननिर्जितप्रभं स्वमुखपराजितकान्तिम् अत एव ह्रिया लज्जया नतं नम्रं सनालं नालसहितम् एकचरणावस्थानादिति शेषः। काञ्चनं सौवर्णं हंसस्य हिरण्मयत्वात् इति शेषः। अम्बुजन्म जलजं कमलम् इत्यर्थः। किं विद्रुमदण्डमण्डितं प्रवालदण्डभूषितं चरणस्य रक्तत्वात् इति शेषः। पीतं पीतवर्णं हिरण्मयत्वात् अम्भः प्रभुचामरं च वरुणप्रकीर्णकं च किमु इति अबुद्ध बुद्धवान् उत्प्रेक्षितवान् इति भावः। भावार्थः शयानं हंसं दृष्ट्वा नलस्य मनसि बहवो विचाराः समागताः। स्वमुखपराजितकान्तियुतः अत एव लज्जया अयं हंसः किं सनालयुतं सुन्दरं कमलम् अस्ति उत वा प्रवालदण्डविभूषितं वरुणदेवस्य चामरम् अस्ति। एवं बहुप्रकारेण सः नलः चिन्तितवान् विचारितवान्। विशेषः आत्मानननिर्जितप्रभं निर्जिता प्रभा यस्य सः निर्जितप्रभः। आत्मनः आननम् आत्माननः आत्माननेन निर्जिता प्रभा यस्य सः आत्मानननिर्जितप्रभः। सनालं नालेन सहितं सनालं। काञ्चनं काञ्चनस्य विकारः। अम्बुजन्म अम्बुनः जन्म यस्य तत्। विद्रुमदण्डमण्डितं विद्रुमस्य दण्डः विद्रुमदण्डः तेन मण्डितं शोभितम्। अम्भप्रभुचामरम् अम्भसः प्रभुः अम्भप्रभुः अर्थात् वरुणः। अम्भः प्रभोः चामरम् अम्भप्रभुचामरम्। बुध अवगमने इत्यस्य धातोः रूपम् अबुद्ध। अलङ्कारः पद्येऽस्मिन् लज्जां प्रति निर्जितप्रभस्य पदस्य अर्थं हेतुः वर्तते। अतः पदार्थहेतुकं काव्यलिङ्गम् अलङ्कारः वर्तते। पूर्वार्धे उत्तरार्धे च उत्प्रेक्षाद्वयम् अबुद्ध इत्यनया क्रियया सह अम्बुज चामरयोः
कर्मता संबंधेन तुल्य योगिता अलंकारो वर्तते। इदानीं नलस्य पादुकां वर्णयति कविः। नलस्य पादुका वर्णनं कृतावरोहस्य हयादुपानहौ ततः पदे रेजतुरस्य बिभ्रति तयोः प्रवालैर्वनयोस्तथाम्बुजैर्नियोद्धुकामे किमुबद्धवर्मणि। पदच्छेदः कृत अवरोहस्य हयात् उपानहौ ततः पदे रेजतु अस्य बिभ्रति तयोः प्रवालैः वनयोः तथा अम्बुजैः नियोद्धुकामे किमु बद्धवर्मणि। अन्वयः ततः हयात् कृतावरोहस्य तस्य उपानहौ बिभ्रति पदे तयोः वनयोः प्रवालैः तथा अम्बुजैः नियोद्धुकामे अतः बद्धवर्मणि रेजतुः किमु। शब्दार्थः ततः हंसदर्शनानन्तरं हयात् अश्वात् कृतावरोहस्य विहितावतरणस्य अस्य नलस्य उपानहौ पादत्राणौ वर्मरूपे इति भावः। बिभ्रति धारयति पदे चरणे तयोः पूर्वयोक्तयोः वनयोः विपिनसलिलयोः पल्लवैः तथा तेन प्रकारेण अम्बुजैः कमलैः नियोद्धुकामे युद्धकामे अतः वद्धवर्मणि संबद्ध कवचे रेजतुः शुशुभाते किमु इति उत्प्रेक्षते। भावार्थः हंसदर्शनानन्तरं राजा नलः अश्वात् कृतावतरणस्य पादत्राणौ धारयति तयोः द्वयोः चरणयोः सलिलकाननयोः पल्लवैः तेनैव प्रकारेण योद्धुकामः सन्नद्धकवचे सति शुशुभाते किम् इति द्योत्यते। विशेषः हयात् पदात् इति अपादानार्थे पंचमी। कृतावरोहस्य कृतः अवरोहः येन सः कृतावरोहः तस्य कृतावरोहस्य। अलङ्कारः पद्येऽस्मिन् यथासङ्ख्यस्य उत्प्रेक्षायाः अंगाङ्गिभावरूपः शङ्करालङ्कारः वर्तते। इदानीं नलस्य हंसग्रहणं पठन्तु। विधाय मूर्तिं कपटेन वामनीं स्वयं बलिध्वंसि विडम्बिनीमयम् उपेतपार्श्वः चरणेन मौनिना नृपः पतङ्गं समधत्तपाणिना। पदच्छेदः विधाय मूर्तिं कपटेन वामनी स्वयं बलिध्वंसि विडम्बिनी अयम् उपेतपार्श्वः चरणेन मौनिना नृपः पतंगम समधत्त पाणिना। अन्वयः अयं नृपः स्वयं कपटेन वामनीं बलिध्वंसि विडम्बिनीं मूर्तिं विधाय मौनिना चरणेन उपेतपार्श्वः पाणिना पतंगम समधत्त। शब्दार्थः अयं एष नृपः राजा नलः इत्यर्थः। स्वयं आत्मना न तु अनुचरेण कपटेन छलेन वामनीं ह्रस्वां बलिध्वंसि विडम्बिनीं भगवद्वामनानुकारिणीं मूर्तिं शरीरं विधाय। यद्यपि नलः विशालकायः वर्तते किन्तु हंसं गृहीतुं सः वामनीं मूर्तिं विधाय अर्थात् शरीरं लघूकृत्य मौनिना मौनयुक्तेन निःशब्देन इत्यर्थः। चरणेन पादेन उपेतपार्श्वः आसादितहंस सामीप्यः सन् पाणिना करेण पतंगम तम पक्षिणं हंसं समधत्त जग्राह इत्यर्थः। सः आत्मानं वामनीं मूर्तिं निर्माय आत्मानं लघूकृत्वा हंसपार्श्वं गत्वा तं गृहीतवान् इति भावः। विशेषः वामनीं वामनस्य इयं वामनीं बलिध्वंसि विडम्बिनीं बलिं ध्वंसयतीति बलिध्वंसी वामनः बलिध्वंसिनं विडम्बयतीति बलिध्वंसि विडम्बिनी ताम बलिध्वंसि विडम्बिनीं मौनिना मौनम अस्यास्तीति मौनी तेन मौनिना उपेत पार्श्वः उपेतं पार्श्वं येन सह उपेत पार्श्वः। अस्मिन् पद्ये स्वभावोक्ति अलङ्कारस्य उपमायाश्च संसृष्टिः अलङ्कारो वर्तते। अस्मिन् पाठे अस्माभिः नलस्य हंसग्रहणोपायः पठितः। भवान् पठितवान् यद् आदौ नलः हंसं दृष्टवान्। सः हंसः स्वप्रियाभिः हंसीभिः साकं सरोवरे रममाणः आसीत्। तासु काश्चन प्रियाः युवत्यः आसन् काश्चन च बालाः आसन् अर्थात् यौवन समीपे आसन्। तं हंसं दृष्ट्वा तं गृहीतुकामः नलः तत्र गच्छति। सः अश्वात् अतीव मंदस्वरेण अवतरति पुनः
मंदस्वर चरणेन अर्थात शब्द रहित चरणेन तत्र गत्वा तम सहसा गृह्णाति। अयम अत्र कवेः हंसस्य शयनं यद्वर्णितं तत् अतीव मनोहारी वर्तते। हंसः कथं तत्र गत्वा शयनं कृतवान् तं दृष्ट्वा कविः उत्प्रेक्ष्यते यदयं वरुणस्य चामर इव प्रतीयते। तद् दृष्ट्वा नलोपि चकितचकितः जायते। सः अपि अतीव प्रेम्णा तं हंसं पश्यति। पुनः तं दृष्ट्वा तत्पार्श्वे अतीव मंदगत्या गच्छति, ध्वनिरहित चरणेन गच्छति। तत्र गत्वा च तं सहसा गृह्णाति। इत्येतावत् अस्माभिः अत्र अस्मिन् पाठे पठितम्। अनन्तरम् इदानीम् अग्रे अग्रिमवृत्तान्तं वयं पठिष्यामः। धन्यवादः।